शतभिषा नक्षत्रे कुंभराशौ जातस्य सतीश नामधेयस्य रामू नामधेयस्य वनिता नाम्न्याः कुशाल नामधेयस्य ऋषिका नाम्न्याः भूमिका नाम्न्याः गुरु नामधेयस्य सर्वेषां कुटुम्बानां यजमानस्य गोत्रोद्भवस्य ओम तत्तद्गोत्रोद्भवस्य अन्नपूर्णानाम्न्याः भवानीनाम्न्याः आनन्दकुमार नामधेयस्य ओम गीतानाम्न्याः प्रेमा नागेश नामधेयस्य भार्गव नामधेयस्य मीनाक्षी नाम्न्याः तुलसी नाम्न्याः उमापति नामधेयस्य गीता नाम्न्याः पुरुषोत्तम नामधेयस्य रविशंकर नामधेयस्य शैलजा नाम्न्याः गजानन नामधेयस्य सीता नाम्न्याः कविता नाम्न्याः श्री गिरीश नामधेयस्य श्वेता नाम्न्याः अनंत नामधेयस्य रविकुमार नामधेयस्य प्रेमा नाम्न्याः प्रज्वल नामधेयस्य ऐश्वर्या नाम्न्याः काव्या चंद्रम्मा नाम्न्याः काव्या नाम्न्याः विजयलक्ष्मी नाम्न्याः तरुण नामधेयस्य तेजस्विनी नाम्न्याः संजीव कुमार नामधेयस्य शैला वेंकट नामधेयस्य मेघना नाम्न्याः मंजू नामधेयस्य प्रसन्न कुमार नामधेयस्य रमेश नामधेयस्य सुरेश नामधेयस्य मंजुला नाम्न्याः अन्नपूर्णानाम्न्याः भवानीनाम्न्याः आनन्दकुमार नामधेयस्य कान्तीनाम्न्याः दिष्णितानाम्न्याः यजत्नामधेयस्य पुरुषोत्तम नामधेयस्य विजयानाम्न्याः रामधेयस्य विजयलक्ष्मीनाम्न्याः सुहास नामधेयस्य साई लक्ष्मितानाम्न्याः शैलजानामधेयस्य रविशंकर नामधेयस्य शैलजानाम्न्याः गीतानाम्न्याः उमादेवी नाम्न्याः गीतानाम्न्याः भार्गव नामधेयस्य प्रेमा नागेश नाम्न्याः अभिषेक नामधेयस्य मीनाक्षी नाम्न्याः पूर्णिमा श्रीनिवास नाम्न्याः सुरेश नामधेयस्य शैला वेंकट नाम्न्याः रमेश नामधेयस्य श्रद्धा सबूरी भक्तमंडली नामांकिता सर्वेषां साई भक्त महाजनानां क्षेमास्थैर्य विजय वीर्य अभयानंदायिरारोग्यादि अष्टैश्वर्याभिवृद्ध्यर्थं धर्मार्थ काम मोक्ष चतुर्विध फलपुरुषार्थ सिद्ध्यर्थं विशेषेण समस्त सन्मंगलावाप्त्यर्थं समस्त अभ्युदयार्थं च मासे मासे कर्तव्ये एतन्मास प्रयुक्त श्री सत्यनारायण स्वामी देवतामुद्दिश्य श्री सत्यनारायण स्वामी देवता प्रीत्यर्थं तथा सत्य साई सत्यव्रतांगभूतं महागणपति प्रार्थना पूजा पूर्वक आदित्यादि नवग्रह पूजा पूर्वक साई सत्यव्रत पूजाख्यं कर्म करिष्ये इति संकल्प्य ततंगा